ॐ गजाननं भूतगणादिसेवितं कवितजम्बोफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। ॐ भूर्भुवः श्रीसिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। पादयोः पाद्यं समर्पयामि श्रीगणेशाय नमस्तयोः अर्घ्यं समर्पयामि श्रीगणेशाय नमः। मुखे आचमनीयं जलं समर्पयामि पञ्चामृतस्नानं समर्पयामि तथा शुद्धोदकजलस्नानं समर्पयामि। वस्त्रं यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यसादं पुरस्ताद् आयि समग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्ति तेजः यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते चन्दनान् लेपनं गन्धद्वारां दुरादर्शां नित्यविष्णां करीषिणीं ईश्वरीं सर्वभूतानां तामेहोपायश्रीं चन्दनान् लेपनं समर्पयामि। अक्षतान् समर्पयामि पुष्पं च समर्पयामि। ॐ भूर्भुवः स्वः श्रीसिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ॐ काण्डात् प्ररोहन्ति परुखवर्गस्वरेवानो दुर्विप्रतनुशास्त्रेण सतेन च दुर्वाङ्कुरान् समर्पयामि श्रीसिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ततः नैवेद्यं नाभ्यासीदन्तरिक्षगो श्रीष्णोद्योः समवर्तता पद्भ्यां भूमिर्दिशा श्रोत्रा तथा लोकान् कल्पयन् नैवेद्यं निवेदयामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि हस्तमुखो प्रक्षालनार्थाय जलं समर्पयामि। ततः कृतायाः पूजायाः सद्गुण्यार्थे द्रव्यदक्षिणां समर्पयामि। ततः प्रार्थना ॐ गजाननं भूतगणादिसेवितं कवितजम्बोफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। ॐ भूर्भुवः स्वः श्रीसिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। प्रार्थनापूर्वकं पुष्पाञ्जलिं समर्पयामि नमस्करोमि श्रीगणेशाय नमो नमः।